वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदीवर्गे इदमस्ति 40तमं सत्रम् अस्ति। अस्मिन् 40तमे सत्रे सर्वेषां भवतां हार्दं स्वागतम्। शुद्धिकौमुदी पुस्तके 51-शततमं पृष्ठं वयं परिशीलितवन्तः। ततः अग्रे इदानीं 52-100तमं पृष्ठं परिशीलयामः। तत्र प्रथमं वाक्यम् अस्ति, शर्मवर्यः उपन्यस्तुं नगरान्तरं गतवान्। कश्चन शर्मा अस्ति, लक्ष्मीनारायण शर्मा, रंगनाथ शर्मा इति किमपि तस्य नाम अस्ति। गौरवेण शर्मवर्यः इति कश्चन वदति। शर्मवर्यः अद्य नगरे नास्ति। कुत्र गतवान् इति चेत् सः नगरान्तरं गतवान्, अन्यत् नगरं गतवान् अस्ति। किमर्थम् इति प्रश्ने कृते सति उत्तरं वदति एषः, शर्मवर्यः उपन्यस्तुं नगरान्तरं गतवान्। उपन्यासं करोति, प्रबोधनं करोति, व्याख्यानं करोति इत्यर्थे एकमेव क्रियापदं वक्तव्यं चेत् उपन्यस्यति इति वक्तव्यम्। शर्मवर्यः प्रतिदिनम् उपन्यस्यति। अद्य सः नगरे नास्ति, नगरान्तरं गतवान्। किमर्थम् इति चेत् उपन्यस्तुं नगरान्तरं गतवान्। उपन्यस्यति तुमुन् प्रत्ययान्ते, तुमुन् प्रत्यये कृते सति उपन्यस्तुम् इति रूपं भवति इति मत्वा कश्चन वाक्यम् उक्तवान् अस्ति। किन्तु उपन्यस्तुम् इति अपशब्दः। उपन्यसितुम् इति प्रयोक्तव्यम्। उपन्यस्यति इति लट्लकारे यदि प्रयोगः क्रियते तस्य तुमुन्नन्तं रूपं भवति उपन्यसितुं, न तु उपन्यस्तुं। किमर्थम् इति चेत् उपन्यस्यति इत्यत्र उप तथा नि इति द्वाभ्याम् उपसर्गाभ्यां युक्तः क्षेपणार्थकः असु धातुः, असु क्षेपणे इति धातुः। पूर्वम् उपसर्गद्वयम् उप नि इति। स च धातुः असुक्षेपणे धातुः सेट् अस्ति। अतः तुमुनि इट् स्यादेव। तुमुन्नन्तं रूपं यदा वक्तव्यं भवति तदा इड् सहितं रूपमेव वक्तव्यं भवति। निष्ठायां, निष्ठा इत्युक्ते कृत कृतवतु, निष्ठायाम् इडभावयुक्तं रूपं दृष्ट्वा कृतप्रत्यये सति उपन्यस्तम्, उपन्यस्तः, उपन्यस्ता इति रूपाणि भवन्ति। कृतवतु प्रत्यये सति उपन्यस्तवान्, उपन्यस्तवती इत्येव रूपाणि भवन्ति। अतः निष्ठायाम् इडभावयुक्तं रूपं दृष्ट्वा तत्सादृश्यात् भ्रान्त्या तुमुनि अपि इडभावोपेतं रूपं प्रयुञ्जते केचन। उपन्यस्तवान्, उपन्यस्तवती अस्ति, तद्वदेव उपन्यस्तुम्
इति भ्रान्त्या केचन प्रयोगं कुर्वन्ति, किन्तु तथा न। क्तप्रत्यये क्तवतु प्रत्यये चेत् तत्र तु इड्रहितं रूपमेव। गजाननः विद्यालये उपन्यस्तवान्, काचित् भगिनी उपन्यस्तवती इत्येव रूपम्। किन्तु तुमुन् प्रत्ययान्ते कृते उपन्यसितुम् इत्येव वक्तव्यम्। अग्रे गच्छामः। शैत्यकाले अपि तर्तुं मम इच्छा भवति एव। तरणं करोति इति वयं शब्दद्वयं वदामः, पदद्वयं वदामः। मिलित्वा क्रियापदं वक्तव्यं चेत् तरति इति वदामः। बाहुभ्यां तरति, जले तरति इत्यादि वाक्यानि वदामः। तस्य क्रियापदस्य तुमुन्नन्तं रूपं वक्तव्यं भवति चेत् तर्तुम् इति वदामः। शैत्यकाले अपि तर्तुं मम इच्छा भवति एव इति वाक्यम् अस्ति। किन्तु तर्तुम् इति अपशब्दः। तरितुम् अथवा तरीतुम् इति प्रयोक्तव्यं, न तु तर्तुम् इति। किमर्थम् इति चेत् तृ धातुः सेट् अस्ति। तृ प्लवनतरणयोः इति धातुः यः अस्ति सः अस्ति सेट्। तुमुनि वृतो वा इति सूत्रेण इतः विकल्पेन दीर्घः भवति। दीर्घे प्राप्ते तरीतुम् इति रूपं, दीर्घस्य अभावे तरितुम् इति च रूपं भवति। धातोः सेट्कत्वात् इड्रहितं तुमुन्नन्तरूपं तु नास्ति। तुमुन् प्रत्यये कृते सति इट् भवत्येव, तत्सहितमेव रूपं प्रयोक्तव्यं तरितुं। किन्तु दीर्घः विकल्पेन अस्ति, दीर्घः भवति चेत् तरीतुम् इति वक्तव्यम्। आर्धधातुकस्य इड् वलादेः इति सूत्रेण इडागमः। कुत्र इट् भवति, कुत्र इट् न भवति इति अस्मादृशानां मनसि कश्चन संशयः भवितुम् अर्हति। मध्ये मध्ये अस्माभिः तद्विषयेपि बृहद्धातुकुसुमाकरः ग्रन्थः परिशीलनीयः, अथवा संस्कृतभारत्या एव इड् व्यवस्था इत्येव एकं पुस्तकं प्रकाशितम् अस्ति। केषां धातूनाम् इट् भवति, कदा न भवति इति विवरणं सर्वं तत्र अस्ति। तस्य परिशीलनं कर्तुम् अर्हन्ति भवन्तः। अग्रिमं वाक्यं परिशीलयामः। दुष्टः शुनकः स्वामिना बद्धव्यः। केचन शुनकाः भवन्ति, ते दशनशीलाः भवन्ति। दशनं तेषां स्वभावः भवति। अतिथयः गृहं गच्छन्ति, किन्तु ते न जानन्ति शुनकः दशति इति। अतः सः वदन्नस्ति, दुष्टः शुनकः स्वामिना बद्धव्यः। बद्धव्यः इति असाधुः प्रयोगः। बन्धव्यः इति प्रयोक्तव्यम्। बद्धव्यः नास्ति, बन्धव्यः। नकारसहितं रूपं प्रयोक्तव्यं भवति। बन्धः इति नकार न, तत्र धातुः बन्ध बन्धने इति धातुः। बन्ध इति नकारसहितः धातुः। तस्य तव्यति तव्यत् प्रत्यये कृते सति नकारस्य लोपस्य न कापि प्रसक्तिः। अतः नकारः तथैव तिष्ठति एव।
धातुः एव बन्धधातुः अस्ति। अनन्तरम् अतः बन्धव्यम् इत्येव रूपम्। बद्धव्यम् इति यः असाधु प्रयोगः क्रियते तस्य मूलं किम् इति यदि परिशीलनं कुर्मः तस्य मूलं तु तव्यदन्त रूपं क्तप्रत्ययान्त सदृशम् इति भ्रान्तिः। क्तप्रत्ययः भवति चेत् मया शुनकः बद्धः, अश्वः बद्धः अस्ति, तथैव क्तवतु प्रत्ययान्तं रूपमपि तथैव। राजा अश्वं बद्धवान्, स्वामी शुनकं बद्धवान्। तत्र बद्धः बद्धवान् इत्येवं प्रयोगः अस्ति। तं प्रयोगं स्मृत्वा तद्वदेव तव्यति अपि बद्धव्यम् इति प्रयोगं कदाचित् कुर्याम। क्तप्रत्यये सति अनिदिताम् इति सूत्रेण नकारस्य लोपः भवति। बन्धव्यं बन्ध धातुः यः अस्ति तस्मिन् धातौ विद्यमानः नकारः लोपं प्राप्नोति। अतः बद्ध इति रूपं तव्यति न नकारलोपः। क्तप्रत्यये सति नकारस्य लोपः, क्तवतु प्रत्यये सति नकारस्य लोपः, तव्यत् प्रत्यये सति नकारस्य लोपः न भवति। अतः नकारसहिततया एव बन्धव्यम् इति प्रयोक्तव्यम्। बन्धनीयम् इत्यत्र तु वयं नकारसहितं रूपमेव वदामः, तत्र अस्माकं संशयः न भवति। किन्तु तव्यत् प्रत्यये सति बद्धव्यम् इति कदाचित् वदेम, तत्रापि बन्धव्यम् इत्येव वक्तव्यम्। अग्रिमं वाक्यमस्ति। कार्यक्रमार्थं के आह्वायितव्याः इति चिन्तनीयम्। अस्माकं गृहे वा विद्यालये वा कश्चन कार्यक्रमः निश्चितः भविष्यति। तस्मिन् कार्यक्रमे कस्य कस्य आह्वानं करणीयम् इति चिन्तनं प्रवर्तमानम् अस्ति। कस्य कस्य आह्वानं करणीयम् इति पृथक् न वदामः, के आह्वयितव्याः इति वाक्यस्य प्रयोगं कश्चन करोति। आह्वयितव्याः इति अपशब्दः, आह्वातव्याः इति प्रयोक्तव्यम्। कस्य कस्य आह्वानं करणीयम् इति अथवा के आह्वातव्याः इति वा प्रयोगः करणीयः। किमर्थम् इति चेत् स्पर्धार्थकः ह्वेञ् धातुः, ह्वेञ् स्पर्धाया इति धातुः, सः धातुः एजन्तः, ह्वेञ् एकारः अस्ति, अतः सः धातुः एजन्तः। अतः आदेचः उपदेशे अशिति इति सूत्रेण धातोः आत्वं तव्यति परे। आङ् इति उपसर्गः, ह्वेञ् धातुः, अनन्तरं तव्यत् प्रत्ययः अस्ति। तत्र आत्वं भवति, अनन्तरम् आह्वातव्यम् इति रूपस्य सिद्धिः भवति। एतस्य धातोः अनिट्कत्वात् न इडागमः, आह्वयितव्यम् इत्यादि इकारसहितं रूपम् इड् सहितं रूपं तु न भवति। अतः आह्वातव्यम्। कः अतिथिः आह्वातव्यः?
स्त्री चेत् का महोदया आह्वातव्या, के जनाः आह्वातव्याः, एवं वाक्यप्रयोगः करणीयः। अग्रिमं वाक्यं, भगवतः नाम सहस्रवारं जप्तव्यम् इति गुरुः उक्तवान्। शिष्यस्य काचित् समस्यायाः परिहारार्थं भगवतः नामस्मरणं करणीयम् इति गुरुः आदिष्टवान्। सः गुरुः उक्तवान् अस्ति, भगवतः नाम सहस्रवारं जप्तव्यम् इति गुरुः उक्तवान् अस्ति। जप्तव्यम् इति रूपम् असाधु, जपितव्यम् इति प्रयोगः करणीयः। जप धातुः जपति, भक्तः मन्त्रं जपति, भगवतः नाम जपति, अहं जपामि, एवं प्रयोगः भवति। तस्य धातोः, जप धातोः तव्यत् प्रत्यये कृते सति आर्धधातुकस्य इड्वलादेः इत्यनेन इडागमः भवति। अतः जप्तव्यं नास्ति, जपितव्यम् इति रूपं भवति। इड्रहितं रूपं कथमपि न सिद्ध्यति। अतः इड् सहितमेव रूपं प्रयोक्तव्यम्। मया भगवतः नाम जपितव्यम्, एवं वाक्यं वक्तव्यम्। अग्रिमं वाक्यमस्ति, एवं त्वया न इच्छितव्यम्। एते सर्वे अत्यन्तं सामान्याः दोषाः। कदाचित् अनवधानात्, कदाचित् अज्ञानात् एते दोषाः सम्भवन्ति। स्मारणार्थम् अत्र पुनः लेखनं कृतमस्ति। एवं त्वया न इच्छितव्यम् आसीत्। इच्छति इति लट्लकारे क्रियापदमस्ति, तव्यति इच्छितव्यम् इति भ्रमः भवति। किन्तु इच्छितव्यम् इति अपशब्दः। एष्टव्यम् इति प्रयोक्तव्यम्। इच्छार्थकस्य इष धातोः, इषु इच्छायाम् इति धातुः, तस्य धातोः तव्यति गुणे गुणः भवत्येव। इष धातुः अस्ति, ए इति भवति। एष्टव्यम् इति रूपं भवति। लटितु इषु गमियमां छः इति सूत्रेण शेपरे छः छकारस्य आदेशः भवति। तदा इच्छति इति रूपं भवति। यद्यपि धातुः इषु धातुः, छकारः आगच्छति, इच्छति इति रूपं सिद्धं भवति लट्लकारे। तव्यति तु छकारस्य न प्रसक्तिः। अतः इष धातुः अस्ति, तव्यति अस्ति, तव्यत् पुरतः अस्ति, तदा गुणः भवति एष्टुम् इति भवति। एष्टुम् तो एषितव्यम्, तुमनि अपि तथैव एष्टुम् इति भवति। तथैव तव्यति एष्टव्यं रूपं भवति, एष्टव्यम् इत्येव। अग्रिमं वाक्यं, भिक्षुकाय वस्त्रं ददन् धनिकः सन्तुष्टः। ददन् इति अपशब्दः, ददत् इति वक्तव्यम्। वयं शत्रन्तरूपाणाम् अभ्यासं कृतवन्तः स्याम। भाषाबोधनवर्गेषु, प्रगतवर्गेषु शत्रन्तानां पाठनं क्रियते। कथम् अभ्यासं कारयामः?
पुल्लिंगे गच्छन् पठन् लिखन् वदन् इत्येवं रूपाणि भवन्ति। स्त्रीलिंगे गच्छन्ति पठन्ति लिखन्ति वदन्ति इत्येवं रूपाणि भवन्ति। नपुंसकलिंगे गच्छत् हसत् वदत् विकसत् इत्यादीनि रूपाणि भवन्ति। वाक्यानि अपि तादृशानि वदामः। वाहनं गच्छत् अस्ति इति वदामः। वाहनम् इति नपुंसकलिंग शब्दः, अतः वाहनं गच्छत् अस्ति, शत्रुप्रत्ययः नपुंसके। पुष्पं विकसत् अस्ति इति वदामः। तथैव भ्रान्त्या धनिकः भिक्षुकाय वस्त्रं ददन् अस्ति। गच्छन् पठन् लिखन् इतिवत् ददाति इत्यस्यापि ददन् इति कदाचित् वदेम। ददन् इति अपशब्दः। ददत् इति वक्तव्यं, पुल्लिंगे अपि ददत् इत्येव। शत्रन्तात् पुंसि प्रथमैकवचने उगिदचां सर्वनामस्थाने अधातोः इति सूत्रेण नुम् आगमः भवति। नुम् इत्यस्य आगमः भवति। तस्मात् गच्छन् पठन् लिखन् इत्यादीनि रूपाणि सिद्ध्यन्ति। गच्छन् पठन् लिखन् इत्यादिषु सर्वत्रापि। अथ प्रथमैकवचने नकारस्य श्रवणं भवति अन्यत्र सर्वत्र। दा धातुः तृतीयगणीयः। वयं जानीमः धातवः दशसु गणेषु विभक्ताः सन्ति इति वयं जानीमः। दा धातुः तृतीयगणे प्रविष्टः अस्ति, अतः दा धातुः तृतीयगणीयः। तृतीयगणीयाः धातवः शतरी नाम शत्रुप्रत्यये सति अभ्यस्तसंज्ञां प्राप्य द्वित्वं प्राप्नुवन्ति। अभ्यस्तम् इति काचित् संज्ञा, अभ्यस्तसंज्ञां प्राप्नुवन्ति। अभ्यस्तसंज्ञां प्राप्य अनन्तरं द्वित्वं प्राप्नुवन्ति। नाभ्यस्तात् छतुः इति सूत्रेण नुमः निषेधः। गच्छन् पठन् लिखन् इत्यादिषु किमर्थं नकारः श्रूयते? सर्वत्र नुम् अस्ति, अत्र नुमः निषेधः अस्ति। नुमः निषेधः। तस्मात् प्रथमैकवचने नकारः न श्रूयते, अपितु तकारः एव शत्रु प्रत्यये। शत् यः तकारः अस्ति सः तकारः एव श्रूयते। तृतीयगणीयानां सर्वेषामपि शत्रन्तानां एषा एव स्थितिः। अतः धनिकः दरिद्राय निर्धनाय वस्त्रं ददत् अस्ति। ददत् सः सन्तुष्यति। व्याघ्रं दृष्ट्वा बालकः बिभ्यत् अस्ति। बिभ्यन् अस्ति न, बिभ्यत् अस्ति बालकः। एवमेव धनिकः ददत् अस्ति इत्येव वक्तव्यं, न तु ददन् अस्ति इति। अग्रिमं वाक्यमपि शत्रुप्रत्ययसम्बद्धमेव अस्ति। बालिका कार्यं कुर्वन्ती सम्भाषणं करोति। इदमिदानीम् उक्तं। गच्छन् इति पुल्लिङ्गे भवति, स्त्रीलिङ्गे गच्छन्ति पठन्ति लिखन्ति हसन्ति इत्येवं रूपाणि भवन्ति। करोति इत्यस्य पुल्लिङ्गे शत्रन्ते कुर्वन् इति रूपं, स्त्रीलिङ्गे कुर्वन्ति इति कदाचित् वदेम। बालिका कार्यं कुर्वन्ती सम्भाषणं करोति इति वाक्यं। कुर्वन्ति इति अपशब्दः। कुर्वती इति प्रयोक्तव्यम्। पठन्ति लिखन्ति इत्यादिषु नुम् दृश्यते। अदाङ्गत्वे सति एव शतरि स्त्रियां नुम् भवति। अदाङ्गत्वं
अत् तत्र भवेत् अंगे तदस्ति चेत् नुम् श्रूयते स्त्रियाम् कृञ् धातुः अष्टमगणीयः अष्टमगणीयस्य शतरि न अदन्ताङ्गत्वम् अंगं यदस्ति तद् अदन्तं न भवति अतः न नुम् तस्मात् कुर्वती इत्येव रूपं न तु कुर्वन्ति अतः बालिका कार्यं कुर्वती अस्ति इत्येव रूपम् एवमेव द्वितीय तृतीय पंचम सप्तम नवमगणीयानामपि न नुम् द्वितीयगणीयानां याति प्रभृतीनां धातूनां विकल्पेन नुम् अन्येषां न अतः कुत्र नुम् भवति कुत्र नुम् न भवति इति विषये किंचित् जागरूकता वोढव्या सर्वे भवन्तः जानन्ति एव वयं सरलस्य एकस्य उपायस्य आश्रयणं कुर्मः क्रियापदस्य लट् लकार रूपं यदस्ति तस्मिन् रूपे प्रथम पुरुषे एकवचने गच्छति पठति लिखति इत्यादीनि यानि रूपाणि सन्ति तत्र अन्ते ति इति यदस्ति तस्मात् पूर्वं ह्रस्वः अकारः अस्ति चेत् यथा गच्छति पठति लिखति तीतः पूर्वं ह्रस्व अकारः अस्ति ह्रस्व अकारः अस्ति चेत् नुमि स्त्रीलिंगे अवश्यं शतरि स्त्रीलिंगे अवश्यं नुम् करोतु तदा गच्छन्ति पठन्ति लिखन्ति वदन्ति इति नकारकरणेन नाम नुम् योजनेन कोऽपि दोषः नास्ति यदि ह्रस्वः अकारः न भवति अन्यः कोऽपि वर्णः भवति यथा ददाति ददाति इत्यत्र ति इत्येतस्मात् पूर्वम् आकारः अस्ति अतः तत्र स्त्रीलिंगे शतरे अस्माभिः नुम् न करणीयम् ददति बालिका पुस्तकं ददति अस्ति करोति इति क्रियापदं स्वीकुर्मः करोति ति इत्यस्मात् पूर्वम् ओकारः अस्ति ह्रस्व अकारः नास्ति अतः स्त्रीलिंगे नुम् न करणीयं कुर्वती इति रूपम् शृणोति इत्यस्ति शृणोति तीतः पूर्वम् ओकारः अस्ति अकारः नास्ति ह्रस्व अकारः नास्ति अतः तत्रापि नुम् न करोतु शृण्वती अस्ति शक्नोति शक्नुवती अस्ति बिभेति बिभेति तीतः पूर्वम् एकारः अस्ति तस्मात् कारणात् तत्रापि स्त्रीलिंगे बिभ्यति इति रूपं नकाररहितं रूपम् तस्य सूत्रस्य आश्रयणं कुर्मः चेत् दोषः न भवति ह्रस्व अकारः नास्ति चेत् वयं नुम् न कुर्मः चेत् दोषः न भवति तस्यापि कुत्रचित् अपवादः अस्ति यथा इदानीम् उक्तमस्ति केषाञ्चित् धातूनाम् अन्तिमे गणे याति प्रभृतीनां द्वितीयगणीयानां याति प्रभृतीनां धातूनां विकल्पेन नुम् अस्ति तत्र कदाचित् एषा व्यवस्था कदाचित् कष्टं जनयेत् कष्टं न जनयति नुम् सहितं रूपमपि अस्ति इति अन्यः दर्शयितुं शक्नुयात् अङ्गीकुर्मः चिन्ता करणीया नास्ति सो एतस्य आश्रयणेन वयं सुखेन दोषं विना प्रयोगं कर्तुं शक्नुमः नुम् विषये अग्रिमं पृष्ठं पश्यामः 45-100 पृष्ठम् प्रथमं वाक्यमस्ति कार्यं क्रियमाणः सः वेतनं लभते कार्यं क्रियमाणः सः वेतनं लभते
दोषः। किं वक्तव्यं? कार्यं कुर्वन् सः अथवा कार्यं कुर्वाणः सः वेतनं लभते इति वाक्यस्य प्रयोगः करणीयः। क्रियमाणः इति रूपं भवति, क्रियमाणः इति रूपमेव न भवति इति न। क्रियमाणः इति पदम् अस्थाने, यद्यपि तद् पदं भवति किन्तु पदमत्र अस्थाने प्रयुक्तम् अस्ति। क्रियमाणः इत्यत्र कर्मणि शानच् क्रियते, तस्य शानच् प्रत्ययः क्रियमाणम् इति रूपं भवति। उपरि निर्दिष्टे वाक्ये कर्त्रर्थे प्रत्ययः शत्रुप्रत्ययः शानच् प्रत्ययः वा अपेक्षितः। इदानीं कार्यं कुर्वन् सः वेतनं प्राप्नोति इति वदामः चेत् कुर्वन् इत्यत्र शत्रुप्रत्ययः कर्तरि। कार्यं कुर्वाणः वेतनं प्राप्नोति इति वदामश्चेत् कुर्वाणः इत्यत्र शानच् प्रत्ययः, सः प्रत्ययः अपि कर्तरि एव, उभयत्रापि कर्तरि एव प्रत्ययः। उपरि निर्दिष्टे वाक्ये कर्त्रर्थे प्रत्ययः शत्रुप्रत्ययः शानच् वा अपेक्षितः। कुत्र? कार्यं क्रियमाणः सः वेतनं लभते इति वाक्यं। तस्मिन् वाक्ये वस्तुतः कर्त्रर्थे प्रत्ययः अपेक्षितः आसीत्। एतस्य अधिकं विवरणम् एवम् अस्ति। नमति इत्यत्र कर्त्रर्थे तिप् नमति इति वाक्यं स्वीकुर्मः। रामः इति कश्चन अस्ति, श्रीरामः न, रामः इति कश्चन सामान्यः अस्ति, सः भगवन्तं नमति, अतः एषः नमन् रामः इति वाक्यं वदामः। नमति इत्यत्र कर्त्रर्थे तिप् प्रत्ययः नमति इत्यत्र। नम धातुः परस्मैपदी, अतः शत्रुप्रत्ययः। शत्रुप्रत्ययान्तं नमन् इति रूपं, तद्रूपं कर्तुः विशेषणं भवति। यथा देवं नमन् रामः, देवम् इति तद् कर्मपदं, तस्य द्वितीया विभक्तिः प्रयुक्ता अस्ति। रामः इत्यस्य विशेषणमस्ति नमन् इति, अतः प्रथमा विभक्तिः नमन् रामः। रामः कर्ता, नमन् इत्यस्ति कर्त्रर्थे शत्रुप्रत्ययः, नमन् रामः इति। एतद् शत्रुप्रत्ययः कर्तरि। वन्दते इत्यत्र नमति इत्यर्थे एव वन्दते इति अन्यत् क्रियापदं स्वीकृतमस्ति, किन्तु नमति इत्यत्र नम धातुः परस्मैपदी, वन्दते इत्यत्र एषः धातुः अस्ति आत्मनेपदी अस्ति। वन्दते इत्यत्र कर्त्रर्थे तङ्, वदि धातुः आत्मनेपदी, वदि अभिवादनस्तुत्योः इति धातुः अस्ति, सः धातुः आत्मनेपदी, अतः शानच् प्रत्ययः। सर्वेषां परस्मैपदी धातूनां परस्मैपदी धातुभ्यः शत्रुप्रत्ययः, आत्मनेपदी धातुभ्यः शानच् प्रत्ययः कर्तरि। शानच् प्रत्ययान्तं वन्दमानः इति रूपं कर्तुः विशेषणम्। अतः किम् अभवत्? देवं वन्दमानः रामः, रामः देवं वन्दमानः अस्ति, तो वन्दमानः रामः अत्र अस्ति, वन्दमानः रामः इति। एवं पूर्वोक्तौ उभौ अपि शत्रुशानचौ कर्त्रर्थे स्तः, द्वयोरपि अर्थः कर्ता इत्येव, अतः तदन्तं रूपं कर्तुः विशेषणं भवति। शत्रन्तं रूपं भवतु शानजन्तं रूपं वा भवतु, तद् कर्तुः विशेषणं भवति। रामेण पाठः पठ्यते,
इत्यत्र पठधातोः कर्मणि तङ् तङ् नाम आत्मनेपदप्रत्ययाः ता आतां झ था सातां ध्वम् इड्वहि महिं इति तेषां प्रत्ययानां परस्मैपद आत्मनेपदम् इति नाम। पठधातोः कर्मणि तङ् नाम आत्मनेपदप्रत्ययः, अतः शानच प्रत्ययः। तदन्तं रूपं कर्मणः विशेषणम्। पूर्वोक्ते वाक्यद्वयेपि शत्रन्तं रूपम् अथवा शानजन्तं रूपं यदासीत् तद् कर्तुः विशेषणम् आसीत्। अस्मिन् वाक्ये तु शानजन्तं रूपं कर्मणः विशेषणं भवति, तदन्तं रूपं कर्मणः विशेषणं। यथा रामेण पठ्यमानः पाठः। रामः एकं पाठं पठन् अस्ति, सः पाठः अतीव सरलः अस्ति इति अहं किमपि वक्तुम् इच्छामि। रामेण पठ्यमानः पाठः अत्यन्तं सरलः अस्ति, अथवा रामेण पठ्यमानः पाठः अतीव आकर्षकः अस्ति। वाक्यं भवितुमर्हति रामेण पठ्यमानः पाठः। एतस्मात् स्पष्टं यत् कर्त्रर्थे शतृशानचौ चेत् तदन्तं रूपं कर्तुः विशेषणं भवति। कर्त्रर्थे प्रत्ययः चेत् तद् शत्रन्तं वा भवतु शानजन्तं वा भवतु कर्तुः विशेषणं भवति। तस्मात् क्रियमाणः सः, पठ्यमानः रामः इत्यादयः प्रयोगाः न सम्भवन्ति। एतद् सम्यक् अस्माभिः ज्ञातव्यमस्ति। अग्रिमं वाक्यमपि तत्सदृशमेव अस्ति। उष्यमाणं गृहं। कस्मिंश्चित् गृहे कश्चन वसति, तेन उष्यमाणं गृहं। तथैव मार्गेण कश्चित् गच्छति, तेन गम्यमानः मार्गः। एवं वाक्यप्रयोगः कदाचित् श्रूयते। उष्यमाणं गृहं गम्यमानः मार्गं रूपं कर्मणः एव विशेषणं भवति। पूर्वमस्माभिः पठितमस्ति। उष्यमाणः गम्यमानः इत्यादिषु कर्मणि शानच् कृतमस्ति। तदन्तरूपस्य विशेष्यभूतौ गृहमार्गौ न हि कर्मभूतौ। कर्म अस्ति चेत् कर्मणः विशेषणं भवति। इदानीं तत्र उष्यमाणं गम्यमानम् इत्यत्र कर्मणः विशेषं भवितुं नार्हतः। किमर्थमिति चेत् गृहं वा मार्गः वा तत्र कर्मभूतं नास्ति। अतः एतादृशी आनुपूर्वी सर्वथा न संभवति। एतादृशी वाक्यरचना न संभवति, अयोग्या भवति। तर्हि कथं वक्तव्यम् इति चेत् यत्र उष्यते तद्गृहं, येन गम्यते सः मार्गः इति यत्तच्छब्दयोः साहाय्येन अपेक्षितः अर्थः अवगमनीयः भवति। मया उष्यमाणं गृहं यदस्ति तद् बहु कास्ट्ली अस्ति, महार्घं। मया उष्यमाणं गृहं महार्घम् अस्ति इति वक्तुम् इच्छामि, किन्तु सा आनुपूर्वी न शोभते। कथं वक्तव्यं तर्हि इति चेत् मया यत्र उष्यते तद्गृहं महार्घम् अस्ति, तथा वाक्यप्रयोगः करणीयः। येन गम्यते सः मार्गः, मया येन गम्यते सः मार्गः अत्यन्तं विशालः अस्ति, मया गम्यमानः मार्गः विशालः अस्ति इति न वक्तव्यम्। येन गम्यते सः मार्गः विशालः, एवं वक्तव्यं भवेत्। केनचिदपि प्रत्ययान्तेन पदेन अयं भावः प्रकाशयितुं न शक्यः। प्रकारान्तरेण
यत् तत् शब्दयोः प्रयोगेण कथमपि निर्वाहः करणीयः। प्रादेशिकभाषासु अधिकरणादीनामपि विशेषणत्वेन क्रिया प्रयुज्यते। अतः तादृशानां विषये अवधानं स्यात्। तादृशानि अन्यानि कानिचन उदाहरणानि यथा क्रियमाणः आपणः। अहं सर्वदा तत्र गच्छामि, ततः वस्तूनि क्रीणामि, तस्य आपणस्य विषये किमपि वक्तव्यम् अभवत्, तदा अहं वदामि मया क्रियमाणः आपणः। तथा न वक्तव्यं, यत्र वस्तूनि क्रियन्ते सः आपणः इति वक्तव्यम्। शय्यमानः प्रकोष्ठः, सर्वदा मया तस्मिन् प्रकोष्ठे एव शयनं क्रियते, अतः वदामि मया शय्यमानः प्रकोष्ठः स्वच्छः नास्ति। तथा न वक्तव्यम्, यत्र शय्यते सः प्रकोष्ठः स्वच्छः नास्ति। गम्यमानं लोकयानं, प्रतिदिनं लोकयानेन गच्छति सः, स वदति मया गम्यमानं लोकयानम् अद्य विलम्बेन आगतं। न, मया येन लोकयानेन गम्यते अथवा येन जनाः गच्छन्ति तद् लोकयानं विलम्बेन आगतं, तथा वक्तव्यम्। सुप्यमाना शय्या, शय्या अस्ति, तस्यां शय्यायाम् अहं प्रतिदिनं स्वपिमि, मया सुप्यमाना शय्या इति वाक्यं वदामि। न वक्तव्यं मया यत्र सुप्यते सा शय्या, सर्वत्र यत् तत् शब्दयोः साहाय्येन निर्वहणम्। लिख्यमानं कागदं, कागदे अहं लिखामि, यत्र लिखामि, यत्र लिख्यते तद् कागदम् इति वक्तव्यं, लिख्यमानं कागदं न। उपविश्यमानः आसन्दः, अहम् आसन्दे प्रतिदिनम् उपविशामि, मया उपविश्यमानः आसन्दः दृढः नास्ति इति न वक्तव्यम्। मया यस्मिन् उपविश्यते सः आसन्दः अथवा यत्र उपविश्यते सः आसन्दः दृढः नास्ति इति वक्तव्यम्। स्नायमाना नदी, नद्यां स्नानं क्रियते, अनन्तरं वदति सः मया स्नायमाना नदी स्वच्छा अस्ति। न वक्तव्यं तथा, मया यस्यां स्नायते सा नदी स्वच्छा अस्ति, एवं वाक्यप्रयोगः करणीयः। अतः सर्वत्रापि शानच् प्रत्ययः इति तु सत्यं, किन्तु शानच् प्रत्ययः कस्मिन् अर्थे अस्ति, कर्तृर्थे अस्ति वा कर्मणि अस्ति वा इति सम्यक् ज्ञात्वा तद् मनसि निधाय एव अस्माभिः वाक्यप्रयोगः करणीयः। अत्र अद्यतनं पाठं समापयामि। नमो नमः।